संजावानो वेदते सुजमय अग्निर्देवा मलमः सूरचक्रसु विश्वेनो देवा अवसागमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः कृतेरैरङ्गैर्पुष्टुवागुं ससनु प्रियसे मरिते परितं यदायु शतमिन्दु शरदो अन्ति देवा यथा न शक्राधरसन्तनो नाम उदासो यत्र पितरो भवन्ति मानु मध्याहिरिकथायुर्गन्तो अदितिजोरदितिरन्तरिक्षमदिति माता सपिता सपुत्रः विश्वे देवा अदितिः पञ्चजन अदितिर्जातमदितिसर्वम् द्योः शान्तिरन्तरिक्षं शान्तिः पृथ्वी शान्तिरापः शान्तिरोपदयः शान्तिः वनस्पतयः शान्तिः